ॐ श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिर्हर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते सन् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य तृतीयः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र आदौ तावत् रुदविदमुषग्रहिसोऽपि प्रच्छत्संश्च इत्यत्र प्रच्छधातुः यः पठितः तस्य प्रच्छधातोः विहितस्य सनः इट् आगमः भवतु इत्येतदर्थं किरः पञ्चभ्यः इति सूत्रं पठितं। कृ गृ दृङ् धृङ् प्रच्छ एभ्यः सनः इट् स्यात् इति सूत्रस्य अर्थः दृष्टः। पिपृच्छिषति इति प्रच्छधातोः रूपं, तदनन्तरं किरादीनाम् अन्येषामपि चतुर्णां रूपाणि दृष्टानि। चिकरिषति, जिगरिषति, जिगलिषति इत्यादीनि। तत्र उक्तम् अत्रेटो दीर्घः नेष्टः दिदरिषते इति इत्यत्र नाम इदं भाष्यवचनं वार्तिकपरं भवति इति। ततः कथम् उद्दिधीर्षुः इति अस्य प्रयोगस्य साधुत्वं, यतोहि इडागमः विहितः अस्ति खलु इति चेत् तत्र उक्तं किरादि भिन्नः यः धातुः धृङ् धृङ् वा वर्तते तस्य उद्दिधीर्षुः इति प्रयोगः सिद्धः भवति। अत एव तत्र मूले बहुवादिकयोः धृङ् धृञोरिति गृहाण इत्युक्तम्। ततः तत्र सनः किद् विधायकं सूत्रम् अस्माभिः अग्रिमं पठितम् इको झल् इति। नाम रुदविदमुष इति इत्यादिसूत्रसमनन्तरमेव इको झल् इति सूत्रं भवति अष्टाध्याय्यां तत्पठितम्। इगन्ताज्झलादिः सन् कित् स्यात् बुभूषति इति तत्र रूपं साधितं। बुभूषति इत्येतस्य च सर्वेषु लकारेषु, नाम बुभूष इति सन्नन्तस्य सर्वेषु लकारेषु अस्माभिः रूपाणि पठितानि च। ततः तत्र अग्रिमः धातुः दीङ् इति ईषदिव अस्माभिः आरब्धः। अस्य रूपाणि तु नोक्तानि वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। इको झल् इगन्तादिति सना आक्षिप्तधातुविशेषणत्वात् तदन्तविधृतिभावः सन्किदिति रुदविदमुषग्रही इत्यतः असंयोगाल्यट् कित् इत्यतश्च तदनुवृत्तेरिति भावः बुभूषतीति कित्वान्नोणः उकः परत्वान्नेट् इति। सनिग्रहगुहोश्चैत्यनेन नेट् इति अस्माभिः गतपाठे एव अत्र दृष्टम् इति। एतावान् विशेषः तत्र अस्मत्क्रमे गते पाठे प्रवृत्तः अयं तृतीयः पाठः सन्प्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् सन्प्रकरणस्यास्य अस्मत्क्रमे तत्र चतुर्थः पाठः आरब्धो भवति। अत्र अग्रे दीङ् इति धातोः विषये चर्चा क्रियमाणा वर्तते। दीङ् इति अयं धातुः अस्माभिः दानार्थे पठितः। तत्र मीनादिमिनोति दीङ्गान् ल्यपि च इत्यत्रापि अस्य धातोः चर्चा प्रवृत्ता। किञ्च दिवादिगणे तत्र वस्तुतः दिवादिगणे तु एषः दीङ् क्षये क्षयार्थकत्वेन दृश्यते। गणान्तरे तु प्रायः न स्यात् इति। तत्र सत्यं तत्र नाम
दिवादिगणीयः एव दीङ् क्षये इति भवति धातुः दातुम् इच्छति दिदीषते इति रूपमत्र भवति। व्याख्याता किं कथयति तत् पश्यामः। सनः कित्वान् गुणः इति, नाम कित्वं केन, इकोझल् इत्यनेन एव, यतोहि इगन्तः अयं धातुः वर्तते, अतः। समीचीनं। कथयति दिङः ङित्वात् पूर्ववत्सनः इति आत्मनेपदम् इति। अग्रे कथयति एज् विषयत्वाभावादिति, मूले उक्तं खलु एज् विषयत्वाभावात् मीनादिमिनोदि दीङान् ल्यपि च इति आत्वन्। एज् विषये एव तेन आत्वं क्रियते। कथयति कित्वे गुणनिषेधादिति भावना। सनः कित्वे सति गुण एव न भवति, गुण न भवति चेत् एज् विषयत्वं न भवति, नाम एज् अत्र न लभ्यते, एचः अत्र प्रसङ्गः एव न भवति, एचः प्रसङ्गः अत्र न भवति इति कृत्वा प्रकृते आत्वमपि न भवति मीनादिमिनोति इत्यादिना खलु। कथयति अत एवेति, मूले पश्यन्तु, अतएव सनिमीमा, कथमस्ति सूत्रं, सनिमीमा घोरबलवशकपदपदामच इस् इति सूत्रे मा धातोः पृथङ् मी ग्रहणं कृतम् इति वानव। तत्र अस्य सूत्र, नाम एतेन सूत्रेण किं क्रियते तत् किञ्चिदत्र विचारयामः यदि विषयः इतोपि स्फुटः भवति। तत्र सनिमीमा, नाम तत्र सनिप्रत्यये सकारादौ परतः मीमादयः एते अत्र परिगणिताः, एतेषाम् अङ्गानाम् अचः स्थाने इस् इति आदेशः भवति। मित्सति, प्रमित्सति इत्यादयः तत्र इत्यादीनि उदाहरणानि भवन्ति। समीचीनं। तर्हि तदेव कथयति, किं कथयति नाम अतएव सनिमीमा इति सूत्रे पृथक् मा धातोः पृथङ् मी ग्रहणं कृतम्, एवं खलु। कुतः कथयति यद्येज् विषयात् अन्यत्रापि आत्वं स्यात् तदा मीमेति पृथक् ग्रहणम् अनर्थकं स्यात् वा न वा। मी इत्येव पठेत्, अथवा मा इत्येव पठेत्, एवं खलु इति अत्र उच्यते। परन्तु प्रकृते सनिपरतः, नाम सनः कित्वात् प्रकृते एज् विषयत्वमेव न भवति, एज् विषयत्वं न भवति चेत् आत्ममपि न भवति, आत्मं न भवति इति कृत्वा तत्र नाम एतं विषयं पुरस्कृत्यैव तत्र सनिमीमा इत्यत्र मा धातोः पृथक्तया ग्रहणं कृतं वर्तते, एवं खलु इति कश्चन विशेषः। इदं सूत्रमग्रे आगमिष्यति, पठनीयमस्ति अस्माभिः, इतोपि न पठितं वर्तते। किं सनिमीमा घोरबलभ इति सन्प्रकरणे एव अस्य चर्चा भविष्यति। अग्रे कथयति व्याख्याता गामादाग्रहणेषु अविशेषः इत्युक्ते इति भावः। अस्य विषयस्य अत्र किञ्चित् अस्मिन् विषये अस्माभिः किञ्चित् अत्र अवगन्तव्यं स्यात्। एषा वस्तुतः परिभाषा भवति। परिभाषायाः को अर्थः नाम गामादाग्रहणेषु अविशेषः। कस्मिन् विषये अविशेषः उच्यमानः अस्ति इति चेत् लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति इत्यस्ति। नाम प्रकृते यदि सनिमीमा इत्यत्र मा धातोः पृथक्तया ग्रहणं न क्रियेत, मी धातोः एव पृथक्तया मी धातोरेव ग्रहणं क्रियेत, तर्हि लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इत्यनया परिभाषया तत्र मी इत्यस्यैव ग्रहणं भवति, मा इत्यस्य ग्रहणं न भविष्यति, कृतात्वस्य ग्रहणं न भविष्यति इति लक्षणप्रतिपदोक्तपरिभाषया एव सिद्ध्यति खलु। परन्तु तस्याः एका अपवादपरिभाषा अस्ति, का गामादाग्रहणेषु अविशेषः। नाम तत्र नाम लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति गामादा इति धातुत्रये न प्रवर्तते इति भावः। तत्र एवं चेत् नाम अविशेषश्चेत् तर्हि मी ग्रहणेन मा इत्यस्यापि ग्रहणं भवेत्, मा इति ग्रहणेन मी इत्यस्यापि ग्रहणं भवेत्।
तथा चेत् तर्हि प्रकृतसूत्रे मा इत्यस्य ग्रहणम् अनर्थकं खलु स्यात्, तथापि मा ग्रहणं कृतम्। अतः एतत् मा ग्रहणं ज्ञापयति यत् एजविषयात् तत्र एजविषये सत्येव मीनादि विनोति इति आत्वं प्रवर्तते, एजविषयात् भिन्नस्थले इदमात्वं न प्रवर्तते। प्रकृते च एजविषयत्वं न भवति खलु, एजविषयत्वं न भवति इति कृत्वा आत्वमपि न भवति मीनादि विनोति दीनान्यपि च इति अत्र सैद्धान्तिकः विचारः। यद्यपि अयं विचारः मूले नोक्तः, तथापि भवन्तः अत्र यथामति शृण्वन्तु। गामादाग्रहणेष्वविशेषः इति परिभाषा एतावता पूर्वं नागता अस्ति, अग्रे कदाचित् आगच्छेत्। सामान्यतः अयं विचारः अत्र विचारितः इति बुद्धौ स्थापयामः। अन्यथा अपेक्षिते समये पुनः अयं विचारः उपस्थितः भविष्यति। किञ्च सनिमीमाघुरबलव् इति सूत्रमपि पुनः अग्रे पठनीयम् अस्ति। अतः कदाचित् सनिमीमाघुरबलव् इति अपि च गामादाग्रहणेष्वविशेषः इति च परिभाषां पुनः भवन्तः पठित्वा अत्र आगत्य विचारं करिष्यन्ति, तर्हि इतोपि विषयः एषः स्फुटतां यास्यति। प्रातिपदिकग्रहणे प्रातिपदिकनैव किं तद् लक्षणप्रतिलोक्तयोः प्रतिलोक्तस्यैव ग्रहणम् इति एषा तु परिभाषा अस्माभिः असकृतपठिता विचारिता च वर्तते। अस्तु, एवं तर्हि तत्र दिदीषते इति रूपं यत् पूर्वमुक्तं, तस्य रूपाणि कथयामः। ततः परं तत्र अग्रिमं सूत्रं वयं पठिष्यामः। अग्रे के विशेषाः सन्ति इति द्रक्ष्यामः। दिदीषते इति आत्मनेपदं कुतः इति चेत् दीङ् इति ङित्वात् आत्मनेपदी भवति, धातुः आत्मनेपदी भवति इति कृत्वा तत्र आत्मनेपदस्य एव प्रयोगः कर्तव्यः भवति। तत्र दिदीषते, दिदीशेते, दिदीशन्ते, दिदीशसे, दिदीशेथे, दिदीषध्वे, दिदीशे, दिदीशावहे, दिदीशामहे लिटि। दिदीशाञ्चक्रे, दिदीशाञ्चक्राते, दिदीशाञ्चक्रिरे, दिदीशाञ्चक्रिषे, दिदीशाञ्चक्राते, दिदीशाञ्चक्रिड्वे, दिदीशाञ्चक्रे, दिदीशाञ्चक्रिवहे, दिदीशाञ्चक्रिमहे। ततः भुविलिटि दिदीशां बभूव, दिदीशां बभूवतुः, दिदीशां बभूवुः, दिदीशां बभूविथ, दिदीशां बभूवथुः, दिदीशां बभूव, दिदीशां बभूव, दिदीशां बभूविव, दिदीशां बभूविम असिलिटि। दिदीशामास, दिदीशामासतुः, दिदीशामासुः, दिदीशामासिथ, दिदीशामासतुः, दिदीशामास, दिदीशामास, दिदीशामासिव, दिदीशामासिम लुटि। दिदीशिता एवं खलु, दिदीशिता, दिदीशितारौ, दिदीशितारः, दिदीशितासे, दिदीशितासाथे, दिदीशिताद्वे, दिदीशिताहे, दिदीशितास्वहे, दिदीशितास्महे लृटि। दिदीशिष्यते, दिदीशिष्येते, दिदीशिष्यन्ते, दिदीशिष्यसे, दिदीशिष्येथे, दिदीशिष्यद्वे, दिदीशिष्ये, दिदीशिष्यावहे, दिदीशिष्यामहे लोटि। दिदीशतां, दिदीशयतां, दिदीशन्तां, दिदीशस्व, दिदीशयथां, दिदीशध्वं, दिदीशयि, दिदीशावहै, दिदीशामहै। तत्र लङि अदिदीशत, अदिदीशताम्, अदिदीशन्त, अदिदीशथाः, नैव अदिदीशत, अदिदीशयताम्, अदिदीशन्त, अदिदीशथाः, अदिदीशयथाम्, अदिदीशध्वम्, अदिदीशे, अदिदीशावहि, अदिदीशामहि। ततः विधिलिङि दिदीशयत, दिदीशयातां, दिदीशेरन्, दिदीशयथाः, दिदीशयाथां, दिदीशयध्वम्, दिदीशेय, दिदीशेवहि, दिदीशेय, दिदीशेवहि, दिदीशेमहि। आशीलिङि दिदीशीशीष्ट, दिदीशीशीष्ट, दिदीशीशीयास्तां, दिदीशीशीरन्, दिदीशीशीष्ठाः, दिदीशीशीयास्तां, दिदीशीशीध्वं, दिदीशीशीय, दिदीशीशीवहि, दिदीशीशीमहि। ततः लुङि दिदीशीष्ट, दिदीशीयास्तां, नैव दिदीशीष्ट, दिदीशी
दिदिशीष्ट दिधिशिषातां दिधिशिषत दिधिशिष्ठाः दिधिशिषाथां दिधिशीध्वं दिधिषी दिधिषीय नैव दिधिषि दिधिशिषि दिधिशिषि दिधिशिष्वहि दिधिशिष्महि एवं रूपाणि स्युः इति चिन्तयामि। प्रक्रियादोषाः यदि स्युः तर्हि कृपया मार्जयन्तु इति प्रार्थये। लृङ्लकारे अदिदिशिष्यत् अदिदिशिष्यताम् अदिदिशिष्यन् क्षन्तव्यः आत्मनेपदपक्षः खलु अदिदिशिष्यता अदिदिशिष्येताम् अदिदिशिष्यन्त अदिदिशिष्यथाः अदिदिशिष्येथाम् अदिदिशिष्यध्वम् अदिदिशिष्ये अदिदिशिष्यावहि अदिदिशिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अस्तु, अग्रे इदानीं झलादिसनः एव कित्वविषयः अग्रे उच्यमानः वर्तते। अष्टाध्याय्यामपि साक्षात् अग्रिममेव सूत्रं गृहीतं वर्तते, परन्तु निमित्तानि कानिचन भिन्नानि सन्ति। एतावता अस्माभिः इगन्तात् सनः झलादिसनः कित्वं दृष्टं, किञ्च पूर्वं रुदविदमुषग्रहि सुविवृच्छन् संश्चय इति एतेभ्यः धातुभ्यः विहितस्य सनः कित्वं विहितं दृष्टम्। इदानीं तावत् हलन्तेभ्यः धातुभ्यः तत्र झलादिः सन् यः वर्तते तस्य कित्वविषये चर्चा करिष्यते। तदर्थम् अग्रे सूत्रं वर्तते हलन्ताच्च इति। तत्र हलन्तात् इति पञ्चमी विभक्तेः एकवचनं भवति, च इति तु तत्र अव्ययं भवति। प्रकृतसूत्रं प्रति तदेव व्याख्याता कथयति इकोझल् इति पूर्वसूत्रम् अनुवर्तते। रुदविदमुषग्रहि सुविवृच्छः इत्यतः सनि इति असंयोगाल्लिट्कित इत्यतः किदिति च हल् इति लुप्तपञ्चमीकं पदम्। हल् इति लुप्तपञ्चमीकं पदं नाम सूत्रे हल् अन्ताच्च इति। अन्तशब्दः समीपवाची। अत्र किञ्चित् शब्दानां विशिष्टा व्यवस्था अस्ति, पश्यन्तु। हल् इति लुप्तपञ्चमीकं वर्तते, नाम हलः इति अस्ति तत्र। अन्तशब्दस्तु समीपवाची वर्तते, तदाह इक्समीपादित्यादि। अतः सूत्रार्थः द्रष्टव्यः। इक्समीपात् हलः पाराः याः झलादिः, नाम इक्समीपे हल् अपेक्षितः। ततः परः यः झलादिः सन् सः सन् कित् स्यात्, तस्य सनः कित्वं भवति इति उच्यते। किमर्थं नाम इक्समीपात् हलः पर इति एतादृशः अर्थः कुतः उच्यते इति चेत् तस्य दलकृत्यं यदा द्रक्ष्यामः तदा स्पष्टता अस्माकं भविष्यति इति तत्र कश्चन विशेषः सूत्रार्थे दृष्टः। तत्र हलन्तः धातुः गुः संवरणे इति स्वीक्रियमाणः वर्तते। गुः इति अयं भ्वादिगणे धातुः अस्माभिः पठितः। ऊदुपदः या गोहः इत्यपि तत्र पठितमासीत्, भवन्तः स्मरेयुः। तदेव गूहितुम् इच्छति इत्येतस्मिन् अर्थे गूह धातोः कर्मणः समानकृतकादिच्छायां वा इत्यनेन सूत्रेण सन् प्रत्ययः विधीयते। गूः सा। तदनन्तरं प्रकृते यद्यपि लक्ष्यम् अस्ति जुगुक्षति, व्याख्याता तदेव पुरतः उपस्थाप्य जुगुक्षति इति कथयति। अग्रे कथयति सनः कित्वान् न गुणः। एवं खलु, नाम लघुपदगुणः न भवति इति भावः। कित्वञ्च केन? हलन्ताच्च इत्यनेन। यतोहि गुः सन् अत्र पश्यामश्चेत् इक् समीपात् हलः। इक् कः वर्तते? गकारोत्तरवर्ती उकारः। ततः परतः हल् कः वर्तते? हकारः। ततः परतः झलादिः सन् कः वर्तते? सन् इत्येव। अतः प्रकृते तस्य झलादि सनः कित्वं विधीयते, कित्वद्भावात् गुणः न भवति इति। समीचीनम्।
अपि च तत्र उक्तं सनिग्रहगुहोश्च इति ऊदित्वेऽपि नित्यं नेट्। एवं खलु, नाम सनिग्रहगुहोश्च इत्यनेन प्रकृते सनिपरतः अस्य धातोः अनिट्त्वम् उच्यते, अनिट्कत्वम् उच्यते। अन्यथा विकल्पेन अत्र इड्व्यवस्था प्राप्ता आसीत्। केन? स्वरति सूति सूयति धूयूदितो नाम धूयूदितः दितो वा, एवं खलु। तर्हि प्रकृते उदितधातुः अस्ति एषः। अतः सर्वात्मना इटः निवृत्तिः अत्र सनिग्रहगुहोश्च इत्यनेन सूत्रेण क्रियते। तच्च सूत्रम् अस्माभिः पूर्वं पठितमेव वर्तते। इदं जुघुक्षति इति व्याख्यात्रापूर्वमुदाहरणं स्मारितमपि आसीत्, परन्तु कौमुद्याः क्रमे तु अधुना अस्य पठनं वयं कुर्वन्तः स्मः। एवं खलु। अग्रे व्याख्यातप्रक्रियां कथयति। हस्य ढत्वे नाम का स्थितिः जाता? केन ढत्वं? होढः गुढ् सा कथयति भष् भावे। केन? भष् भावः एकाचो बशो भष् झषन्तस्य स्थोः इत्यनेन। घुड् घुढ् सा कत्वषत्वे नाम कत्वं नाम षडहोः कहसि इत्यनेन ढकारस्य ककारः। षत्वं सनः सकारस्य आदेशप्रत्यययोः इत्यनेन षत्वं। ततः वस्तुतः अत्र एतद् भष्भावादिकरणादपि पूर्वं धातोः द्वित्वादिकम् आदौ एव सम्पादनीयं। जुगुः नाम गुः गुः सः संज्ञोः इति गुगुः सः जुगुः सः, तदनन्तरम् एषा सर्वापि प्रक्रिया इति व्याख्यातुः भावः। अतः जुघुक् सा षत्वं जुघुक् ष जुघुक्षा जुघुक्षा इति अत्र सन्नन्तः धातुः सज्जः भवति, सिद्धः भवति। रूपाणि कथयामः। लटि जुगुक्षति जुगुक्षतः जुगुक्षन्ति जुगुक्षसि जुगुक्षथः जुगुक्षथ जुगुक्षामि जुगुक्षावः जुगुक्षामः। लिटि जुगुक्षाञ्चकार जुगुक्षाञ्चक्रतुः जुगुक्षाञ्चक्रुः जुगुक्षाञ्चकर्थ जुगुक्षाञ्चक्रतुः जुगुक्षाञ्चक्र जुगुक्षाञ्चकार जुगुक्षाञ्चकर जुगुक्षाञ्चकृव जुगुक्षाञ्चकृम। भूलिटि जुगुक्षां बभूव जुगुक्षां बभूवतुः जुगुक्षां बभूवुः जुगुक्षां बभूविथ जुगुक्षां बभूवत्थुः जुगुक्षां बभूव जुगुक्षां बभूव जुगुक्षां बभूविव जुगुक्षां बभूविम। असिलिटि जुगुक्षामास जुगुक्षामासतुः जुगुक्षामासुः जुगुक्षामासिथ जुगुक्षामासथुः जुगुक्षामास जुगुक्षामास जुगुक्षामासिव जुगुक्षामासिम। लुटि जुगुक्षिता जुगुक्षितारो जुगुक्षितारः जुगुक्षितासि जुगुक्षितास्थः जुगुक्षितास्थ जुगुक्षितास्मि जुगुक्षितास्वः जुगुक्षितास्मः। लृटि जुगुक्षिष्यति जुगुक्षिष्यतः जुगुक्षिष्यन्ति जुगुक्षिष्यसि जुगुक्षिष्यथः जुगुक्षिष्यथ जुगुक्षिष्यामि जुगुक्षिष्यावः जुगुक्षिष्यामः। लोटि जुगुक्षतु जुगुक्षतात् जुगुक्षतां जुगुक्षन्तु जुगुक्ष जुगुक्षतात् जुगुक्षतं जुगुक्षत जुगुक्षाणि जुगुक्षाव जुगुक्षाम। लङि अजुगुक्षत् अजुगुक्षताम् अजुगुक्षन् अजुगुक्षः अजुगुक्षतम् अजुगुक्षत अजुगुक्षम् अजुगुक्षाव अजुगुक्षाम। ततः विधिलिङि तत्र जुगुक्षेत् जुगुक्षेतां जुगुक्षेयुः जुगुक्षेः जुगुक्षेतं जुगुक्षेत जुगुक्षेयं जुगुक्षेव जुगुक्षेम। आशीलिङि तत्र जुगुक्ष्यात् जुगुक्ष्यास्तां जुगुक्ष्यासुः जुगुक्ष्याः जुगुक्ष्यास्तं जुगुक्ष्यास्त जुगुक्ष्यासं जुगुक्ष्यास्व जुगुक्ष्यास्म। ततः लुङि अजुगुक्षीत् अजुगुक्षीत् इति एकवचने अजुगुक्षीत्
शिष्टाम् अजुघुक्षिषुः अजुघुक्षीः अजुघुक्षिष्टम् अजुघुक्षिष्ट अजुघुक्षिषम् अजुघुक्षिष्व अजुघुक्षिष्म लृङि अजुघुक्षिष्यत् अजुघुक्षिष्यताम् अजुघुक्षिष्यन् अजुघुक्षिष्यः अजुघुक्षिष्यतम् अजुघुक्षिष्यत अजुघुक्षिष्यम् अजुघुक्षिष्याव अजुघुक्षिष्यामः। समीचीनम्। इदानीम् अत्र दलकृत्यं पृच्छ्यते मूले। व्याख्यात्रा यद्यपि तत्र चर्चा न कृता, परन्तु वयं पश्यामः। नैव व्याख्यात्रा अपि चर्चा करिष्यते वा आमां क्रियमाणा अस्ति। ततः पूर्वम् अन्यदेकम् उदाहरणं दत्तमस्ति। बिभित्सति व्याख्याता कथयति भिदेः समः न अयं रौधादिकः धातुः भवति। भिदिर्विदारणे भिनत्ति इत्यादीनि रूपाणि तत्र पठितानि आसन् खलु। अतः भेत्तुम् इच्छति इत्येतस्मिन् अर्थे भिदधातोः सन् भवति। व्याख्याता कथयति भिदेः सनः कित्वान्न गुणः। सनः कित्वं भवति, अतः गुणः न भवति। सम्यक् अत्रापि तथैव अस्ति। नाम हलः समीपः यः न इकः समीपः यः हल् इकः भकारोत्तरवर्ती इकारः, तत्समीपः हल् परतः कः वर्तते दकारः, ततः परतः सञ्झलादिः कित्वद्भावं प्राप्नोति। अतः कित्वात् गुणः न भवति। एवं खलु द्वित्वादिकं कृत्वा धातोः दकारस्य सनि परतः चर्त्वं च विधाय बिभित्सा इति अत्र धातुः सन्नन्तः सिद्धः भवति अस्य। तत्र लटि रूपाणि भवन्ति। अयं धातुः उभयपदी अस्ति तत्र इति कृत्वा अस्य पक्षद्वये रूपाणि भविष्यन्ति। तत्र भिनत्ति भिन्ते इति उभयथा रूपाणि दृष्टानि आसन्, भवन्तः स्मरेयुः। अतः लटि परस्मैपदपक्षे बिभित्सति बिभित्सतः बिभित्सन्ति बिभित्ससि बिभित्सथः बिभित्सथ बिभित्सामि बिभित्सावः बिभित्सामः। आत्मनेपदपक्षे बिभित्सते बिभित्सेते बिभित्सन्ते बिभित्ससे बिभित्सेथे बिभित्सद्वे बिभित्से बिभित्सावहे बिभित्सामहे। लिटि परस्मैपदपक्षे बिभित्साञ्चकार बिभित्साञ्चक्रतुः बिभित्साञ्चक्रुः बिभित्साञ्चकर्थ बिभित्साञ्चक्रतुः बिभित्साञ्चक्र बिभित्साञ्चकार बिभित्साञ्चकर बिभित्साञ्चकृ बिभित्साञ्चकृम। भुविलिटि बिभित्सां बभूव बिभित्सां बभूवतुः बिभित्सां बभूवुः बिभित्सां बभूविथ बिभित्सां बभूवथुः बिभित्सां बभूव बिभित्सां बभूव बिभित्सां बभूविव बिभित्सां बभूविम। असिलिटि बिभित्सामासा बिभित्सामासतुः बिभित्सामासुः बिभित्सामासिथ बिभित्सामासथुः बिभित्सामासा बिभित्सामासा बिभित्सामासिव बिभित्सामासिम। ततः आत्मनेपदपक्षे बिभित्साञ्चक्रे बिभित्साञ्चक्राते बिभित्साञ्चक्रिरे बिभित्साञ्चकृषे बिभित्साञ्चक्राथे बिभित्साञ्चकृड्वे बिभित्साञ्चक्रे बिभित्साञ्चकृवहे बिभित्साञ्चक्रिमहे। लुटि परस्मैपदपक्षे बिभित्सितासि बिभित्सिता बिभित्सितारो बिभित्सितारः बिभित्सितासि बिभित्सितास्थः बिभित्सितास्था बिभित्सितास्मि बिभित्सितास्वः बिभित्सितास्मः। आत्मनेपदपक्षे बिभित्सितासे बिभित्सितासाथे बिभित्सिताद्वे बिभित्सिताहे बिभित्सितास्वहे बिभित्सितास्महे। मध्यमपुरुषे बिभित्सितासे बिभित्सितासाथे बिभित्सिताद्वे उत्तमपुरुषे बिभित्सिताहे बिभित्सितास्वहे बिभित्सितास्महे। लृटि परस्मैपदपक्षे बिभित्सिष्यति बिभित्सिष्यतः बिभित्सिष्यन्ति बिभित्सिष्यसि बिभित्सिष्यथः बिभित्सिष्यथ बिभित्सिष्यामि बिभित्सिष्यावः बिभित्सिष्यामः। आत्मनेपदपक्षे बिभित्सिष्यते बिभित्सिष्येते बिभित्सिष्यन्ते बिभित्सिष्यसे बिभित्सिष्येथे बिभित्सिष्यद्वे बिभित्सिष्ये बिभित्सिष्यावहे बिभित्सिष्यामहे। लोटि परस्मैपदपक्षे बिभित्सतु बिभित्सतात् बिभित्सतां बिभित्सन्तु बिभित्सा बिभित्सतात् बिभित्सतं बिभित्सत बिभित्सानि बिभित्साव बिभित्साम। आत्मनेपदपक्षे बिभित्सतां बिभित्सेतां बिभित्सन्तां बिभित्सः नैव बिभित्सः
सस्व बिभित्सेथां बिभित्सध्वं बिभित्सयि बिभित्सावहै बिभित्सामहै। ततः लङि परस्मैपदपक्षे अबिभित्सत् अबिभित्सताम् अबिभित्सन् अबिभित्सः अबिभित्सतम् अबिभित्सता अबिभित्सम् अबिभित्साव अबिभित्साम। आत्मनेपदपक्षे अबिभित्सता अबिभित्सेताम् अबिभित्सन्त अबिभित्सथाः अबिभित्सेथाम् अबिभित्सध्वम् अबिभित्से अबिभित्सावहि अबिभित्सामहि। ततः विधिलिङ्गि परस्मैपदपक्षे बिभित्सेत् बिभित्सेतां बिभित्सेयुः बिभित्सेः बिभित्सेतं बिभित्सेत बिभित्सेयं बिभित्सेव बिभित्सेम। आत्मनेपदपक्षे बिभित्सेत बिभित्सेत बिभित्सेयातां बिभित्सेरन् बिभित्सेथाः बिभित्सेयाथां बिभित्सेध्वं बिभित्सेय बिभित्सेवहि बिभित्सेमहि। आशीलिङ्गि परस्मैपदपक्षे बिभित्स्यात् बिभित्स्यास्तां बिभित्स्यासुः बिभित्स्याः बिभित्स्यास्तं बिभित्स्यास्ता बिभित्स्यासं बिभित्स्यास्व बिभित्स्यास्म। आत्मनेपदपक्षे बिभित्सीशीष्ट बिभित्सीशीयास्तां बिभित्सीशीरन् बिभित्सीशीष्ठाः बिभित्सीशीयास्तां बिभित्सीशीढ्वं बिभित्सीशीय बिभित्सीशीवहि बिभित्सीशीमहि। ततः लुङि परस्मैपदपक्षे अभित्सीत् अभित्सिष्टाम् अभित्सीष्टाम् एवम् अभित्सीः अभित्सिष्टाम् अभित्सिषुः अभित्सीः अभित्सिष्टम् अभित्सिष्टा अभित्सिषम् अभित्सिष्व अभित्सिष्म। आत्मनेपदपक्षे अभित्सिष्ट अभित्सिषाताम् अभित्सिषत अभित्सिष्ठाः अभित्सिषाथाम् अभित्सिष्ठाः अभित्सिध्वम् अभित्सिषि अभित्सिष्वहि अभित्सिष्महि। लृङि परस्मैपदपक्षे क्षन्तव्य आत्मनेपदपक्षे मया सम्यक् न उक्तानि रूपाणि। अबिभित्सिष्ट अबिभित्सिषाताम् अबिभित्सिषत अबिभित्सिष्ठाः अबिभित्सिषाथाम् अबिभित्सिढ्वम् अबिभित्सिषि अबिभित्सिष्वहि अबिभित्सिष्महि। अस्तु, इदानीं लृङि परस्मैपदपक्षे अबिभित्सिष्यत् अबिभित्सिष्यताम् अबिभित्सिष्यन् अबिभित्सिष्यः अबिभित्सिष्यतम् अबिभित्सिष्यत अबिभित्सिष्यम् अबिभित्सिष्याव अबिभित्सिष्याम। आत्मनेपदपक्षे अबिभित्सिष्यत अबिभित्सिष्येताम् अबिभित्सिष्यन्त अबिभित्सिष्यथाः अबिभित्सिष्येथाम् अबिभित्सिष्यध्वम् अबिभित्सिष्ये अबिभित्सिष्यावहि अबिभित्सिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे प्रकृते एवं दलप्रयोजनं पृच्छ्यते। नाम इकः किं यक्षते इत्युच्यते। तत्र इकोझल् इत्यतः इकः इति अस्माभिः स्वीकृत्य अत्र स्थापितं खलु, तत् कुतः उच्यते कथयति। अत्र हलः इक्समीपत्वाभावान् कित्वम् इति। धातुः अत्र मूलतः धातुः कः भवति इति चेत् यज् धातुः भवति अत्र, एवं खलु। तत्र यज् धातोः सन् विधीयते, अयं झलादिः सन् भवति। अस्य सनः किद्वद्भावः न भवति, एवं खलु। किद्वद्भावाभावे किद्वद्भावः कुतः न भवति? यतोहि प्रकृते इकः समीपः हल् नास्ति। कः हल्? यस्मात् परतः सन् अस्ति, सः कः? यज् धातौ विद्यमानः जकारः वा न वा? तत्र यः जकारः हल् अस्ति, यस्मात् परतः सन् अस्ति, सः तु इगृहीतस्य अकारस्य समीपे अस्ति। यकारोत्तरवर्ती अकारः यः अस्ति, एवं खलु।
एवं तर्हि प्रकृते कित्वाभावप्रतिपादनस्य प्रयोजनं किं? कित्वाभावस्य प्रयोजनं किम् इति चेत् प्रयोजनमिदमस्ति यत् प्रकृते परतः नाम कितः अलाभे सति नाम कित् परकत्वं न लभ्यते इति कृत्वा वचसोपि यजादीनां कित् इत्यनेन यजधातोः सम्प्रसारणं न भवति इति भावः। अन्यथा यकारस्य इ सम्प्रसारणं भवति स्म, इज् इति धातुः लभ्यते स्म, अनिष्टं रूपं भवति स्म, अपेक्षितं यक्षते इति तु न लभ्यते स्म। एवं खलु? यतोहि यजधातोः सन् भवति, किद्वद्भावकारणात् सम्प्रसारणं न भवति, धातोः द्वित्वं भवति, यज् यजस्स, हलादिशेषः य यजस्स, अभ्यास इत्त्वं यि यजस्स, तदनन्तरं व्रश्च भ्रश्च सृज मृज यज भ्राजशांशः इत्यनेन जकारस्य षकारादेशः, यि यशस्स, षडोः कहसि इत्यनेन तत्र षकारस्य ककारः भवति, यि यकस्स, पुनः आदेशप्रत्ययः इत्यनेन सनः सकारस्य षत्वं भवति, यि यक्ष इति सन्नन्तः धातुः सिद्धः भवति। तदेव व्याख्याता कथयति सति तु कित्वे यजेः सम्प्रसारणं स्यादिति भावः इत्युच्यते। अतः इक् समीपात् इत्युक्तम् इति भावः। अयं धातुः उभयपदी भवति, अतः कृत्वा अस्य उभयतः अपि रूपाणि भवन्ति। मूले तु आत्मनेपदपक्षे एव रूपं दत्तमस्ति यक्षते इति। अतः प्रकृते परस्मैपदपक्षे लटि आदौ रूपाणि वदामः। यक्षति यक्षतः यक्षन्ति, यक्षसि यक्षथः यक्षथ, यक्षामि यक्षावः यक्षामः आत्मनेपदपक्षे। यक्षते यक्षेते यक्षन्ते यक्षसे यक्षेथे यक्षध्वे यक्षे यक्षावहे यक्षामहे। ततः लिटि परस्मैपदपक्षे यक्षाञ्चकार यक्षाञ्चक्रतुः यक्षाञ्चक्रुः यक्षाञ्चकर्थ यक्षाञ्चक्रतुः यक्षाञ्चक्र यक्षाञ्चकार यक्षाञ्चक्र यक्षाञ्चकृप यक्षाञ्चकृम भूलिटि। यक्षां बभूव यक्षां बभूवतुः यक्षां बभूवुः यक्षां बभूविथ यक्षां बभूवथुः यक्षां बभूव यक्षां बभूव यक्षां बभूविव यक्षां बभूविम असिरिटि। यक्षामास यक्षामासतुः यक्षामासुः यक्षामासिथ यक्षामासथुः यक्षामास यक्षामास यक्षामासिव यक्षामासिम। ततः आत्मनेपदपक्षे यक्षाञ्चक्रे यक्षाञ्चक्राते यक्षाञ्चक्रिरे यक्षाञ्चकृषे यक्षाञ्चक्राथे यक्षाञ्चकृड्ढे यक्षाञ्चक्रे यक्षाञ्चकृवहे यक्षाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे यक्षिता यक्षितारौ यक्षितारः यक्षितासि यक्षितास्थः यक्षितास्था यक्षितास्मि यक्षितास्वः यक्षितास्मः। आत्मनेपदपक्षे यक्षिता यक्षितारौ यक्षितारः यक्षितासे यक्षितासाथे यक्षिताध्वे यक्षिताहे यक्षितास्वहे यक्षितास्महे। ततः लृटि परस्मैपदपक्षे यक्षिष्यति यक्षिष्यतः यक्षिष्यन्ति यक्षिष्यसि यक्षिष्यथः यक्षिष्यथ यक्षिष्यामि यक्षिष्यावः यक्षिष्यामः। आत्मनेपदपक्षे यक्षिष्यते यक्षिष्येते यक्षिष्यन्ते यक्षिष्यसे यक्षिष्येथे यक्षिष्यध्वे यक्षिष्ये यक्षिष्यावहे यक्षिष्यामहे। ततः लोटि परस्मैपदपक्षे यक्षतु यक्षतात् यक्षतां यक्षन्तु यक्ष यक्षतात् यक्षतं यक्षता यक्षाणि यक्षाव यक्षाम। आत्मनेपदपक्षे यक्षतां यक्षेतां यक्षन्तां यक्षस्व यक्षेथां यक्षध्वं यक्षै यक्षावहै यक्षामहै। ततः लङि परस्मैपदपक्षे अयियक्षत् अयियक्षताम् अयियक्षन् अयियक्षः अयियक्षतम् अयियक्षत अयियक्षम् अयियक्षाव अयियक्षाम। आत्मनेपदपक्षे अयियक्षत अयियक्षेताम् अयियक्षन्त
अयि यक्षथाः अयि यक्षेथाम् अयि यक्षध्वम् अयि यक्षे अयि यक्षावहि अयि यक्षामहि। ततः विधिलिङ्गपरस्मैपदपक्षे यि यक्षेत् यि यक्षेतां यि यक्षेयुः यि यक्षेः यि यक्षेतं यि यक्षेता यि यक्षेयं यि यक्षेव यि यक्षेम। आत्मनेपदपक्षे यि यक्षेता यि यक्षेयातां यि यक्षेरन् यि यक्षेथाः यि यक्षेयाथां यि यक्षेध्वं यि यक्षेय यि यक्षेवहि यि यक्षेमहि। आशीलिङ्गपरस्मैपदपक्षे यि यक्ष्यात् यि यक्ष्यास्तां यि यक्ष्यासुः यि यक्ष्याः यि यक्ष्यास्तं यि यक्ष्यास्त यि यक्ष्यासं यि यक्ष्यास्व यि यक्ष्यास्म। आत्मनेपदपक्षे यि यक्षिषीष्ट यि यक्षिषीयास्तां यि यक्षिषीरन् यि यक्षिषीष्ठाः यि यक्षिषीयास्थां यि यक्षिषीढ्वं यि यक्षिषीय यि यक्षिषीवहि यि यक्षिषीमहि। लुङि परस्मैपदपक्षे अयि यक्षीत् अयि यक्षिष्टाम् अयि यक्षिषुः अयि यक्षीः अयि यक्षिष्टम् अयि यक्षिष्ट अयि यक्षिषम् अयि यक्षिष्व अयि यक्षिष्म। आत्मनेपदपक्षे अयि यक्षिष्ट अयि यक्षिष्ट अयि यक्षिषाताम् अयि यक्षिषाताम् अयि यक्षिषता अयि यक्षिषिष्ठाः अयि यक्षिषाथाम् अयि यक्षिषिध्वं नैव अयि पुनः वदामि अयि यक्षिष्ट अयि यक्षिषाताम् अयि यक्षिषता अयि यक्षिष्ठाः अयि यक्षिषाथाम् अयि यक्षिध्वम् अयि यक्षिषि अयि यक्षिष्वहि अयि यक्षिष्महि इति स्युः इति चिन्तयामि। अग्रे लृङि परस्मैपदपक्षे अयि यक्षिष्यत् अयि यक्षिष्यताम् अयि यक्षिष्यन् अयि यक्षिष्यः अयि यक्षिष्यतम् अयि यक्षिष्यता अयि यक्षिष्यम् अयि यक्षिष्याव अयि यक्षिष्याम। आत्मनेपदपक्षे अयि यक्षिष्यता अयि यक्षिष्येताम् अयि यक्षिष्यन्ता अयि यक्षिष्यथाः अयि यक्षिष्येथाम् अयि यक्षिष्यध्वम् अयि यक्षिष्ये अयि यक्षिष्यावहि अयि यक्षिष्यामहि इति दलप्रयोजनचरितस्य अस्य यजधातोः सन्नन्तानि इमानि रूपाणि भवन्ति। अग्रे कथयति तत्र झलि किं मूले विवर्धिषते नाम इक्समीपस्थः झल् अपेक्षितः एवं खलु। इदानीं विवर्धिषते इत्यत्र धातुः कः इति चेत् वृद् इति वर्तते एवं खलु। तत्र इको झल् इत्यतः झल् स्वीकृतः खलु। अतः सूत्रे तत्र नाम सूत्रार्थः दृष्टः खलु अस्माभिः झलादिः सन् कित् स्यात् इति एवं खलु। तर्हि तत्र सनः झलादित्वं कुतः उच्यते इत्येतस्मिन् विषये अस्ति नाम प्रश्नः नाम दलकृत्यम् एतं विषयमादाय अत्र उपस्थाप्यमानमस्ति इति भावः। तत्र विवर्धिषते इत्युक्तमेव कथयति वृधेः सनिरूपम् एवं खलु। वृद् सन् अस्य इडागमः भवति एवं खलु। आर्धातुकस्य इडबलादेः वृद् इ स कथयति अत्र सनः इति झलादित्वं नेति भावः न। सनः इड् विहितः यदि तर्हि तस्य झलादित्वं कथं सम्पद्यते। यद्यपि इट् तस्यैव अवयवः अङ्गीकुर्मः परन्तु इटि सति झलादित्वं तु अपगतं खलु। झलादित्वम् अधुना नास्ति खलु वा न वा। अतः तत्र वृद् ईस धातोः द्वित्वं वृद् ईस वृद् ईस वर्वृद् ईस ववृद् ईस विवृद् ईस विवृधिस षत्वं विवृधिष धातोः गुणः अपि भवति खलु कित्वमपि नास्ति। अतः विवर्धिष इति धातुः अत्र सम्पन्नः भवति। विवर्धिष इति धातोः अत्र रूपाणि इदानीं द्रष्टव्यानि। आत्मनेपदी भवति अतः तत्र लटि विवर्धिषते विवर्धिषेते विवर्धिषन्ते विवर्धिषसे विवर्धिषेथे विवर्धिषध्वे
विवर्धिषे विवर्धिषे विवर्धिषावहे विवर्धिषामहे लिटि विवर्धिषान् चक्रे विवर्धिषान् चक्राते विवर्धिषान् चक्रिरे विवर्धिषान् चक्रे विवर्धिषान् चक्राते क्षन्तव्यं मध्यमपुरुषे विवर्धिषान् चक्रिषे विवर्धिषान् चक्राते विवर्धिषान् चक्रिड्वे विवर्धिषान् चक्रे विवर्धिषान् चक्रिवहे विवर्धिषान् चक्रिमहे भुविरिटि विवर्धिषां बभूव विवर्धिषां बभूवतुः विवर्धिषां बभूवुः विवर्धिषां बभूविथ विवर्धिषां बभूवथुः विवर्धिषां बभूव विवर्धिषां बभूव विवर्धिषां बभूविव विवर्धिषां बभूविम असिलिटि विवर्धिषामास विवर्धिषामासतुः विवर्धिषामासुः विवर्धिषामास नैव विवर्धिषामासिथ विवर्धिषामासतुः विवर्धिषामास विवर्धिषामास विवर्धिषामासिव विवर्धिषामासिम समीचीनं लुटि विवर्धिषिता विवर्धिषितारौ विवर्धिषितारः विवर्धिषितासे विवर्धिषितासाथे विवर्धिषिताद्वे विवर्धिषिताहे विवर्धिषितास्वहे विवर्धिषितास्महे लृटि विवर्धिशिष्यते विवर्धिशिष्येते विवर्धिशिष्यन्ते विवर्धिशिष्यसे विवर्धिशिष्येथे विवर्धिशिष्यद्वे विवर्धिशिष्ये विवर्धिशिष्यावहे विवर्धिशिष्यामहे लोटि विवर्धिषतां विवर्धिषतां विवर्धिषेतां विवर्धिषन्तां विवर्धिषस्व विवर्धिषेथां विवर्धिषध्वं विवर्धिषै विवर्धिषावहै विवर्धिषामहै ततः लङि अविवर्धिषता अविवर्धिषेताम् अविवर्धिषन्त अविवर्धिषथाः अविवर्धिषेथाम् अविवर्धिषध्वम् अविवर्धिषे अविवर्धिषावहि अविवर्धिषामहि ततः विधिनि विवर्धिषयता विवर्धिषेयातां विवर्धिषेरन् विवर्धिषेथाः विवर्धिषेयाथां विवर्धिषेध्वं विवर्धिषेय विवर्धिषेवहि विवर्धिषेमहि लृङि विवर्धिशिशीष्ट विवर्धिशिशीयास्तां विवर्धिशिशीरन् विवर्धिशीष्ठाः विवर्धिशिशीयास्तां विवर्धिशीध्वं विवर्धिशीशीय विवर्धिशीवहि विवर्धिशीमहि लुङि अविवर्धिशिष्ट अविवर्धिशिषाताम् अविवर्धिशिषता अविवर्धिशिष्ठाः अविवर्धिशिषाथाम् अविवर्धिशीध्वम् अविवर्धिशिषि अविवर्धिशिष्वहि अविवर्धिशिष्महि लृङि अविवर्धिशिष्यता अविवर्धिशिष्येताम् अविवर्धिशिष्यन्त अविवर्धिशिष्यथाः अविवर्धिशिष्येथाम् अविवर्धिशिष्यध्वम् अविवर्धिशिष्ये अविवर्धिशिष्यावहि अविवर्धिशिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। इदानीम् अग्रे कश्चन विशिष्टः विचारः अत्र आरभ्यमाणः वर्तते। तत्र कथयति व्याख्याता ननु त्रिंहू हिंसायम् इति नास्ति हिंसायाम् इति अस्ति। तत्र आकारः टङ्कणदोषकारणात् गतः। त्रिहु हिंसायां तुदादिः नोपदहोऽयं तृण्ह इति तत्र धातुः भवति। कृतानुस्वारस्य निर्देशः नाम तृण्ह इत्यत्र नकारः यः अस्ति तस्य नकारस्य तत्र अनुस्वारः जायते नष्टापदान्तस्य झलि इत्यनेन। कथयति अस्मात् सनः अनिदितां हलुपधायाः ङिति इति नलोपार्थं कित्वमिष्यते। यतोहि रूपं किं साधनीयमस्ति तितृक्षति इति सनः कित्वम् इष्यते। तच्च नाम अस्मात् सनः अनितामिति नलोपार्थम् एवमेव नाम अनिताम् इत्यनेन तृण्ह इत्यत्र नलोपः यदि विधेयः तर्हि परतः कित् खलु अपेक्षितः। अनितां हलुतः किङ् इत्यत्र साक्षात् सूत्रे उक्तं खलु कित् परगत्वम् इति तत्र कितोपि अन्तर्भावः अस्ति
एवं किल। नलोपार्थं कित्वम् इष्यते, तन्नोपपद्यते, न तत् कित्वं सनः न सम्भवति। कुतः? तत्र इक् समीपस्थः हल् नास्ति। तृङ् इत्यत्र तृ इत्यत्र ऋ वर्णः वर्तते, ऋ इति इक् वर्णः वर्तते, तदनन्तरम् अनुस्वारः वर्तते, तदनन्तरं हकारः वर्तते। अतः यस्मात् हलः परतः सन् अस्ति हकारः, सः इक् समीपस्थः नास्ति। इक् समीपस्थः तु अनुस्वारः अस्ति, अतः नोपपद्यते। परन्तु सा समस्या अस्ति। सनः कित्वमपेक्षितम्, अन्यथा तितृक्षति इति रूपं न सेत्स्यति। तितृङ् हिषति इत्यत्र तु विकल्पव्यवस्था अग्रे वक्ष्यते, परन्तु सद्यः तितृक्षति इति आदाय विचारः भवतु। कथयति अग्रे, न ह्यत्र इक् समीपात् अनुस्वारात् सनः परो भवति। कथयति, न हि अत्र इक् समीपात् अनुस्वारात् सन्परः भवति। नाम इक् कः ऋ वर्णः, तत्समीपस्थः कः अनुस्वारः अस्ति, एवं खलु। तस्मात् अनुस्वारात् परतः सन्नास्ति, तस्मात् परतः तु हकारः अस्ति। अत एव कथयति हकारेण व्यवधानात्, अत्र हकारेण व्यवधानं कृतमस्ति। कथयति हकारात् तु परः सन् इक् समीपात् हलः परः न भवति। हकारात् परतः यः सन् भवति सः इक् समीपात् हलः परत्वं न भजते। कुतः? अनुस्वारेण व्यवधानात्, अनुस्वारेण तत्र व्यवधानं भवति इत्यतः आह हल् ग्रहणं जातिपरम् इति। नाम हलन्ताच्च इति सूत्रे हल् ग्रहणं जातिपरं वर्तते। तदेव कथयति हल् त्वजात्याक्रान्तैक अनेकव्यक्तिपरमित्यर्थः। नाम हल् ग्रहणं, हलः जातिः अत्र गृह्यते। जातिः तु सर्वस्मिन्नपि हलि समानैव। सर्वेष्वपि हल्षु हल्त्वजातिः एकैव। यथा सहस्रे घटेषु घटत्वजातिः, घटत्वाख्या जातिः एकैव, तद्वत्। अतः प्रकृते हल् ग्रहणं जातिपरं वर्तते, व्यक्तिपरं नास्ति। शास्त्रे जातिपक्षं व्यक्तिपक्षम् एवं पक्षद्वयमपि आश्रित्य कार्याणि कुर्मः खलु, वा न वा इत्यस्ति। तृङ् इति मूले तृङ्हू इति उक्तं खलु। तर्हि सनः कित्वं लब्धं खलु, अतः नकारस्य लोपः भविष्यति। कथयति तृङ्हु धातोः प्रदर्शनमिदं, नाम मूले धातोः प्रदर्शनमिदं क्रियमाणं वर्तते इति भावः। ऊदितो वर्तते अयं धातुः, अतः स्वरति सूति सूयति धूयोदितो वा इत्यनेन यस्मिन् पक्षे इडभावः, इटः अभावः, तस्मिन् पक्षे तु परतः झलादिः सन् लप्स्यते। यस्मिन् पक्षे इट् भवति तस्मिन् पक्षे झलादिः सन् न लप्स्यते। अतः तत्र झलादेः सनः परकत्वाभावात् हलन्ताच्च इत्यनेन सनः कित्वमपि कर्तुं न शक्यते। कित्वं तस्मिन् पक्षे एव हलन्ताच्च इत्यनेन कर्तुं शक्यते यस्मिन् पक्षे इडागमः नास्ति इति भावः। अत एव कथयति अग्रे तितृक्षतीति ऊदित्वाद् इडभावे रूपम् इति। एवं खलु, न लोपः जातः, तर्हि किमवशिष्टं? तृः इति अवशिष्टं, मानव। तर्हि तृः सन्। कथयति सनः कित्वान्न लोपः, एवं खलु। तृः स इति लघुपदगुणाभावश्च, एवं खलु। तृः तृः सः, तृ तृः ति तृ तृः स, तर तृः स उरुत् इति स्मरन्ति किल। ततृ सः सन्यतः तितृः स, तदनन्तरं कथयति ढत्वकत्वषत्वानि व्याख्यातं। ढत्वं होडः, तितृढ स कत्वं षडोः कहसि, तितृक् स षत्वम् आदेशप्रत्ययोः, तितृकृष तितृक्षा इति धातुः अत्र सम्पन्नः भवति, वा न वा। एवमेव तत्र अग्रे
आम् कथयति इट्पक्षे आह आदौ रूपसिद्धिं वदामः तदनन्तरं सर्वाणि रूपाणि अपि कथयामः नाम सन्नन्तधातोः उभयपक्षे अपि रूपसिद्धिं कथयामः इट्पक्षे आह तित्रिं हिषा तित्रिं हिषति इति कथयति झलादित्वाभावेन कित्वाभावान् न लोपः न इति भावः इति सम्यक् तित्रिक्षति अत्रत्यः विचारः इत्यत्रत्यः विचारः भवतश्चेत् तित्रिं हिषति इत्यत्र तु विषयः स्पष्टः एव अस्ति एवं खलु इति विशेषः अतः अधुना अत्र रूपाणि वयं वदामः तत्र नलोपपक्षे तित्रिक्षति तित्रिक्षतः तित्रिक्षन्ति तित्रिक्षसि तित्रिक्षथः तित्रिक्षथ तित्रिक्षामि तित्रिक्षावः तित्रिक्षामः हिंसां कर्तुम् इच्छति इति भावः यतोहि तृङ्हु हिंसायां हिंसार्थकः धातुः लिटि तित्रिक्षाञ्चकार तित्रिक्षाञ्चक्रतुः तित्रिक्षाञ्चक्रुः तित्रिक्षाञ्चकर्थ तित्रिक्षाञ्चक्रतुः तित्रिक्षाञ्चक्र तित्रिक्षाञ्चकार तित्रिक्षाञ्चक्र तित्रिक्षाञ्चकृव तित्रिक्षाञ्चकृम भुविरिटि तित्रिक्षां बभूव तित्रिक्षां बभूवतुः तित्रिक्षां बभूवुः तित्रिक्षां बभूविध तित्रिक्षां बभूवतुः तित्रिक्षां बभूव तित्रिक्षां बभूव तित्रिक्षां बभूविव तित्रिक्षां बभूविम असिलिटि तित्रिक्षामासा तित्रिक्षामासतुः तित्रिक्षामासुः तित्रिक्षामासिथ तित्रिक्षामासथुः तित्रिक्षामासा तित्रिक्षामास तित्रिक्षामासिव तित्रिक्षामासिम ततः लुटि तित्रिक्षिता तित्रिक्षितारौ तित्रिक्षितारः तित्रिक्षितासि तित्रिक्षितास्थः तित्रिक्षितास्था तित्रिक्षितास्मि तित्रिक्षितास्वः तित्रिक्षितास्मः लृडि तित्रिक्षिष्यति तित्रिक्षिष्यतः तित्रिक्षिष्यन्ति तित्रिक्षिष्यसि तित्रिक्षिष्यथः तित्रिक्षिष्यथः तित्रिक्षिष्यामि तित्रिक्षिष्यावः तित्रिक्षिष्यामः लोटि तित्रिक्षतु तित्रिक्षतात तित्रिक्षतां तित्रिक्षन्तु तित्रिक्ष तित्रिक्षतात तित्रिक्षतं तित्रिक्षत तित्रिक्षाणि तित्रिक्षाव तित्रिक्षाम लङि अतितृक्षत् अतितृक्षताम् अतितृक्षन् अतितृक्षः अतितृक्षतम् अतितृक्षत अतितृक्षम् अतितृक्षाव अतितृक्षाम विधिनि तित्रिक्षेत् तित्रिक्षेतां तित्रिक्षेयुः तित्रिक्षेः तित्रिक्षेतं तित्रिक्षेत तित्रिक्षेयं तित्रिक्षेव तित्रिक्षेम आशीलिङ्गि तित्रिक्षयात् तित्रिक्षयास्तां तित्रिक्षासुः तित्रिक्षाः तित्रिक्षास्तं तित्रिक्षास्ता तित्रिक्षासं तित्रिक्षास्व तित्रिक्षास्म लुङि अतितृक्षीत् अतितृक्षिष्टाम् अतितृक्षिषुः अतितृक्षीः अतितृक्षिष्टम् अतितृक्षिष्ट अतितृक्षिष्म नैव अतितृक्षिषम् अतितृक्षिष्व अतितृक्षिष्म लृङि अतितृक्षिष्यत् अतितृक्षिष्यताम् अतितृक्षिष्यन् अतितृक्षिष्यः अतितृक्षिष्याव नैव अतितृक्षिष्यतम् पुनः वदामि क्षन्तव्यः लृङि अतितृक्षिष्यत् अतितृक्षिष्यताम् अतितृक्षिष्यन् अतितृक्षिष्यः अतितृक्षिष्यतम् अतितृक्षिष्यत अतितृक्षिष्यम् अतितृक्षिष्याव अतितृक्षिष्याम समीचीनम् ततः तत्र नुमः लोपाभावपक्षे नुमः लोपस्य अभावः कथम् उपपद्यते इति अस्माभिः दृष्टमेव तित्रिं हिषति रूपं दत्तमस्ति खलु मूले तित्रिं हिषति तित्रिं हिषतः तित्रिं हिषन्ति तित्रिं हिषसि तित्रिं हिषथः तित्रिं हिषथः तित्रिं हिषामि तित्रिं हिषाव तित्रिं हिषाम इति इमानि रूपाणि भवन्ति समीचीनम् इतः अग्रे लिडादिषु रूपाणि वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते अस्माभिः मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभृविजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च तत्र तिङन्ते सन् प्रकरणस्यास्य अस्माकं क्रमे
एषः चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।